श्रीमद्भागवतमहापुराणं प्रथमस्कन्धः अथ नवमोऽध्यायः. ஒன்பதாவது அத்தியாயம். பீஷ்மர் தர்மருக்கு அறநெறி பற்றி கூறுதல் மற்றும் பீஷ்ம ஸ்துதிஹி. சூத உவாச்ச இதி பீதः பிரஜாத்ரோஹாத் சர்வதர்மவிவித்சயா ततो विनशनं प्रागात् यत्र देवं व्रतोपतत् तदा ते भ्रातरः सर्वे सदश्वैस्वर्णभूषितैः अन्वगच्छन् रथैर्विप्रा व्यासधौम्यादयस्तथा भगवानपि विप्रर्षे रथेन स धनञ्जयः सतैर्व्यरोचत नृपः कुबेर इव गुह्यकैः दृष्ट्वा निपतितं भूमौ दिवश्च्युतमिवामरं प्रणेमुः पाण्डवा भीष्मं सानुगाः सहचक्रिणा तत्र ब्रह्मर्षयः सर्वे देवर्षयश्च सत्तमा राजर्षयश्च तत्रासन् द्रष्टुं भरतपुङ्गवं पर्वतो नारदो धौम्यो भगवान् पादरायणः बृहदश्वो भरद्वाजः सशिष्यो रेणुकासुतः वसिष्ठ इन्द्रप्रमथस्त्रितो कृत्समदोषितः कक्षीवान् गौतमोऽत्रिश्च कौशिकोऽथ सुदर्शनः अन्ये च मुनयो ब्रह्मन् ब्रह्मरातादयो मलाः शिष्यैः उपेता आजग्मुः कश्यपाङ्गिरसादयः तान् समेदान् महाभागान् उपलभ्य वसुत्तमः पूजयामास धर्मज्ञो देशकालविभागवेत् कृष्णं च तत्प्रभावज्ञ आसीनं जगदीश्वरं हृदि स्थं पूजयामास माययोपातविग्रहं पाण्डुपुत्राणुपासीनान् प्रश्रय प्रेमसङ्गतान् अभ्याचष्टानुरागाश्रैरन्धिभूतेन चक्षुषा अहो कष्टमहो न्यायं यद्यूयं धर्मनन्दनाः जीवितुं नार्हतः क्लिष्टं विप्रधर्माच्युदाश्रय्याः संस्थिते तीरथे पाण्डौ पृथा बालप्रजावधूः युष्मत्कृते बहून् क्लेशान् प्राप्ता तोकवती मुहुः सर्वं कालकृतं मन्ये भवतां च यदप्रियं सपालो यद्वशे लोको वायोरिव घणावळिः यत्र धर्मसुतो राजा गदापाणिर्वृकोदरः कृष्णोऽस्त्रीगाण्डिवं चापं सुहृत्कृष्णस्ततो विपत् न ह्यस्य कर्हि चित्राजन् पुमान् वेदविदित्सितं यद्विजिज्ञासया युक्ता मुह्यन्ति कवयोऽपि तस्मादिदं दैवतन्त्रं व्यवस्य भरतर्षभ तस्यानुविहितो नाथ पाहि प्रजाप्रभो एष वै भगवान् साक्षाद् आद्यो नारायणपुमान् मोहयन् मायया लोकं गूढश्चरति वृष्णिषु अस्यानुभावं भगवान् वेदगुह्यतमं शिवः देवर्षिर्नारदः साक्षात् भगवान् कपिलो नृप यं मन्यसे मातुलेयं प्रियं मित्रं सुहृत्तमम् अकरो सचिवं दूतं सौहृदादथ सारथिं सर्वात्मनः समदृशो ह्यद्वयस्यानहङ्कृतेः तत्कृतं मतिवैषम्यं निरवध्यस्य न क्वचित् तथाप्येकान्तभक्त्या
हस्तेषु पश्य भूपानुकम्पितं यन्मे सोंस्त्यजतः साक्षात् कृष्णो दर्शनमागतः भक्त्या वेश्य मनो यस्मिन् वाचायन्नाम कीर्तयन् त्यजन् कळेवरं योगी मुच्यते कामकर्मभिः सदेव देवो भगवान् प्रतीक्षतां कळेवरं यावदितं हि नौम्यहं प्रसन्नः सारुणलोचनोल्लसन् मुखाम्बुजो ध्यानपतश्चतुर्भुजः सूत उवाच युधिष्ठिरस्तदा कर्ण्य शयानं शरपञ्जरे अपृच्छद्विविधान् धर्मान् ऋषीणां चानुशृण्वतां पुरुषस्वभावविहितान् यथा वर्णं यथाश्रमं वैराग्यरागोपादिभ्याम् आम्नातो भयलक्षणान् दानधर्मान् राजधर्मान् मोक्षधर्मान् विभागशः स्त्रीधर्मान् भगवद्धर्मान् समासव्यासयोगतः धर्मार्थकाममोक्षांश्च सहोपायान् यथा मुने नानाख्यानेतिहासेषु वर्णयामास तत्त्ववेत् धर्मं प्रवदतस्तस्य सकालः प्रत्युपस्थितः यो योगिनश्चन्दमृत्योः वाञ्छितस्तुतरायणः तदोपसंहृत्य गिरः सहस्रणीः विमुक्तसङ्गं मन आदिपुरुषे कृष्णे लसत्पीतपटे चतुर्भुजे पुरस्थिते मीलितदृग्व्यधारयत् विशुद्धया धारणया हताशुभः तदीक्षयैवासु गतायुधव्यथः निवृत्तसर्वेन्द्रियवृत्तिविभ्रमस्तुष्टावजन्यं विसृजन् जनार्दनम् ஸ்லோகம் 32 ஸ்லோகம் 43 வரை பீஷ்மஸ்துதி. ஸ்ரீ பீஷ்ம உவாச்ச इति मतिरुपकल्पिता वितृष्णा भगवति सात्वतपुङ्गवे विभूम्नि स्वसुखमुपगते क्वचित् विहर्तुं प्रकृतिमुपेयुषि यद्भवप्रवाहः त्रिभुवनकमनं तमालवर्णं रविकरगौरवराम्बरं दधाने वपुरलककुलावृताननाब्जं विजयसखेरतिरस्तु मे नवद्या युधितुरगरजो विधूम्रविश्व कचलुलितश्रमवार्यलङ्कृतासि मम निशितशरैर्विविध्यमानत्वचिविलसत्कवचेस्तु कृष्ण आत्मा सपदि सखिवचो निशम्य मध्ये निजपरयोर्बलयोरथं निवेश्य स्थितवती परसैर्निकायुरक्ष्णा ऋतवती पार्थसखीरतिर्ममास्तु व्यवहितपृतनामुखं निरीक्ष्य स्वजनवधात् विमुखस्य दोषबुद्ध्या कुमतिमहरदात्मविद्यया यश्चरणरतिः परमस्य तस्य मेस्तु स्वनिगममपहाय मत्प्रतिज्ञां ऋतमधिकर्तुमवप्लुतो रथस्थः
ऋथरथचरणोऽभ्ययाचलद्गुर्हरिरिवहन्तुमिभं गतोत्तरीयः शितविशिखहतो विषेणदंशक्षतजपरिप्लुताततायिनो मे प्रसभमभिससारमद्वधार्थं स भवतु मे भगवान् गतिर्मुकुन्दः विजयरथकुटुम्ब आततोत्रे धृतहयरश्मिनितश्रिये भगवतिरतिरस्तु मे मुमूर्षोर्यमिह निरीक्ष्य हतागतासरूपम् ललितगतिविलासवल्गुहास प्रणयनिरीक्षणकल्पितोरुमालाः कृतमनुकृतवत्य उन्मदान्धाः प्रकृतिमगन् किल यस्य घो भवध्वः मुनिगणनृपवर्यसङ्कुलेन्तः सदसि युधिष्ठिरराजसूय येषाम् अर्हणमुपभेदईक्षणीयो मम दृशिगोचर एषः विरात्मा क्षितिभरमवरोपितुं कुरूणां श्वसनैवासृजतक्षवंशवह्निं तमिममहमनुव्रतार्तिहाङ्घ्रि हृदि परिरभ्य जहामि मर्त्यनीढम् तमिममहमजं शरीरभाजां हृदि धिष्ठितमात्मकल्पितानां प्रतिदृशमिव नैकधार्कमेकं समधिगतोऽस्मि विधूतभेदमोहः இதோடு பீஷ்மஸ்துதி முடிவடைகிறது. சூத உவாச்ச कृष्ण एवं भगवती मनोवाग्दृष्टिवृत्तिभिः आत्मन्यात्मानमावेश्य सोऽन्तश्वास उपारमत् सम्पद्यमानम् आज्ञाय भीष्मं ब्रह्मणि निष्कले सर्वे बभूवुस्ते तूष्णीं वयांसीवदिनात्यये तत्र दुन्दुभयो नेधुर्देवमानववादिताः सशंसुः साधवो राज्ञां कथात्पेतुः पुष्पवृष्टयः तस्य निर्हरणादीनि सम्परेतस्य भार्गव युधिष्ठिरः कारयित्वा मुहूर्तं दुःखितोऽभवत् तुष्टुवुर्मुनयो हृष्टाः कृष्णं तद्गुह्यनामभिः ततस्ते कृष्णहृदयाश्वाश्रमान् प्रययुः पुनः ततो युधिष्ठिरो गत्वा सह कृष्णो गजाह्वयं पितरं सान्त्वयामास गान्धारीं च तपस्विनीं पित्रा चानुमतो राजा वासुदेवानुमोदितः चकार राज्यं धर्मेण पितृपैतामहं विभुः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे युधिष्ठिरराज्यप्रलम्भो नाम नवमोऽध्यायः। हरे नमः हरे नमः हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। हरिः ॐ श्रीगुरुभ्यो नमः।
हरिः ॐ।